हरि ओम। अम्बे अम्बिके बालिके नमानयति कश्चन सशस्त्रश्वकः सुभद्रिकाङ्काम्बीलवासिनीम् विद्युद्दामसमप्रभां मृगपते स्कन्दस्थितां भीषणां कन्याभिः करवालखेटविलसत् दस्ताभिरासेविताम् हस्तैश्चक्रगदासिकेटविशिखां शापङ्गुणं तरजनीं बिभराणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे विलेपनार्थे चन्दनं समर्पयामि। त्वां गन्धर्वा अखनगुस्त्वामिन्द्रस्वां बृहस्पतिः त्वामोषधे सोमो राजा विद्वान्यक्ष्मादमुच्यता। विलेपनार्थे चन्दनं समर्पयामि। चन्दनस्योपरि अलङ्कारार्थे अक्षतान् समर्पयामि। अहिरिव भोगैः परेति बाहुञ्जाया हेतिं परिबाधमानः हस्तघ्नो विश्वावयुनानि विद्वान् पुमान् पुमाग्गो सम्परिपातु विश्वताः। हरिद्रां कुङ्कुमं सकलसौभाग्यद्रव्यं समर्पयामि। ऋतुकालोद्भवपुष्पं समर्पयामि। माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मया ऋतानि पूजार्थं पुष्पाणि प्रतिगृह्यताम्। सेवन्तिका बकुलजम्बकपाटलाब्जै पुन्नागजातिकरवीररसालपुष्पैः बिल्वप्रवालतुलसीदलमालतीभिः स्वां पूजयामि जगदीश्वर मे प्रसीद। ऋतुकालोद्भवपुष्पं समर्पयामि। सायंकाले उपहारनैवेद्यं निवेदयामि।